प्रभावपद्धतिः तृतीया वन्दे तद्रङ्गनाथस्य मान्यं पादुकयोर्युगम् उन्नतानामवनतिः नतानां यत्र चोन्नतिः वन्दे तद्रङ्गनाथस्य मान्यं पादुकयोर्युगम् उन्नतानामवनतिः नतानां यत्र चोन्नतिः निःशेषमम्बरतलं यदि पत्रिका स्यात् सप्तार्णवी यदि समेत्यमशी भवित्री वक्ता सहस्रवदनः पुरुषः स्वयं चेत् लिख्येत रङ्गपतिपादुकयोः प्रभावः वेदोपबृम्मणकुतूहलिना निबद्धं विश्वम्भराश्रुतिभवेन महर्षिणा यत् व्यासेन यच्च मधुसूदनपादरक्षे द्वे चक्षुषी त्वदनुभावमवेक्षितुं नः प्रत्यक्षयन्ति परिशुद्धधियो यथावत् रामायणे रघुपुरन्दरपादरक्षे शश्वत्प्रपञ्चितमिदं परयैव वृत्त्या संक्षेपविस्तरदशासु तवानुभावम् अल्पश्रुतैरपि जनैरनुमीयसे त्वं रङ्गेशपादुनियतं निगमोपगीता सारं तदर्थमुपबृंहयितुं प्रणीतं रामायणं तव महिं नियतः प्रमाणम् तिष्ठन्तु श्रुतयस्ततोऽपि महितं जागर्ति तत्पादुके दत्तादृक्प्रसनाय तावकगुणग्रामाय रामायणम् यस्यासीदरविन्दसम्भवमधुमञ्जीरसिञ्जारव स्पर्धा दुर्धरपादपद्धपणितिः वल्मीकजन्मा कविः भक्तिप्रह्वपुरप्रभञ्जनजटावाटीसनाडी स्फुरत् चूडारग्वदवासना परिमलस्त्याने स्तुमः पादुके रङ्गक्षोणिमृदङ्घ्रिपद्मयुगळी पूर्णप्रपत्तेः फलं निश्चिन्वन्ति विपश्चितः शमधना नित्यं यदुत्तंसनम् मातर्माधवपादुके तव गुणान् कस्तोतुमस्तोकधीः कोटीरेषु यदर्पणप्रणयिनां सेवाक्षणे स्वर्गिणाम् अन्योन्यं क्षिपतामहं प्रथमिका सम्मर्दकोलाहलं विश्वक्सेनविहारवेत्रलतिका कम्पश्चिरालुम्पती योषिद्भूतदृशन्त्यपोढशकटस्थेमानि वैमानिक स्रोतस्मिन्युपलम्भनानि भसितोदञ्चत्परीक्षिन्ति च दूत्यादिष्वपि दुर्वचानि पदयोः कृत्यानि मत्पेव यत् धत्ते तत्प्रणयं तदेव चरणत्राणं वृणे रङ्गिणः वन्दे तन्मधुकैटभारिपदयोर्मित्रं पदत्रद्वयं यत्तद्भक्तिभरानतेन शिरसा यत्र क्वचिद्बिभ्रति द्वित्रब्रह्मविनाडिकावधिपदव्यत्यासशङ्काभरत्रासोत्कम्पदशा विसंस्थूलधृतिः त्रैविष्टपानां गणः पद्माकान्तपदान्तरङ्गविभवोद्रिक्तं पदत्रं भजे यद्भक्त्या नमतां त्रिविष्टपसदां चूडापदेष्वर्पितं नित्यापीतनखेन्दुदीदिति सुधा सन्दोहमुच्चैर्वमति अन्तर्नूनममान्तमन्ति कलसच्छेषा पठच्छद्मना तद्विष्णोः परमं पदत्रयुगलं त्रय्यन्तपर्यन्तगं चिन्तातीतविभूतिकं वितरतु श्रेयांसि भूयांसि नः यत्विक्रान्तिदशासमुत्थितपद
प्रस्यन्दिपातस्त्विनी सख्येनेव सदा न तस्य तनुते मौळौ स्थितिं शूलिनः अम्बुन्यम्बुनिधेरनन्यगतिभिर्मीनैः कियद्गम्यते क्लेशेनापि कियद्व्यलङ्गिरवसोत्तुङ्गैः प्लवङ्गेश्वरैः विज्ञाता कियती पुनः क्षितिभृता मन्थेन गम्भीरता किं तैः केशवपादुका गुणमहाम्भोदेस्तटस्था वयम् पदकमलरजोभिर्वासिते रङ्गभर्तुः परिचितनिगमान्ते पादुके धारयन्तः अविदितपरिपाकं चन्द्रमुत्तंसयन्ते परिणतभुवनं तत्पद्ममध्यासते वा सकृदपि किल मूर्ध्ना शार्ङ्गिणः पादुके त्वां मनुजमनुवहन्तं देहबन्धव्यपाये उपचरति यथार्हं देववर्गस्त्वदीयः स तु नियमितभृत्यो जोषमास्ते कृतान्तः पदसरसिजमेतत्पादुके रङ्गभर्तुः प्रतिनिधिपदवीं ते गाहते स्वेन भूम्ना तदिदमपरथा चेत् तिष्ठतस्तस्य नित्यं कथमिव विदितार्थाः त्वां भजन्ते महान्तः श्रुतिशिरसि निगूढं कर्मणां चोदितानां त्वदवधिविनिवेशं नाधिगन्तुं क्षमाणां परिहसति मुरारेः पादुके बालिशानां पशुवधपरिशेषान् पण्डितो नाम यज्ञान् जनयितुमलमर्घ्यं दैत्यजित्पादरक्षे नमति महति देवे नाकसिन्धोर्विशीर्णाः मुहुरहिपतिचूडा मौलिरत्नाभिघातात् परिणतलघिमानः पातसामूर्मयस्ते पदसरसिजयोस्त्वं पादुके रङ्गभर्तुः मनसि मुनिजनानां मौलिदेशे श्रुतीनां वचसि च सुकवीनां वर्तसे नित्यमेका तदिदमवगतं ते शाश्वतं वैश्वरूप्यम् परिसरविनतानां मूर्ध्नि दुर्वर्णपङ्क्तिं परिणमयसि शौरेः पादुके त्वं सुवर्णं कुहकजनविदूरे सत्पथे लब्धवृत्तेः क्वनु खलु विदितस्ते कोऽप्यसौ धातुवादः बलिमथनविहाराद्वर्धमानस्य विष्णोः अखिलमतिपतद्भिर्विक्रमैरप्रमेयः अवधिमनधिगच्छन् पापराशिर्मदीयः समजनिपदरक्षे सावधिस्त्वन्महिम्ना तटभुवि यमुनायास्तस्तुषीयन्निवेशात् वहति निगमशाखा वैभवं नीपशाखा पदकमलमिदं तत्पादुके रङ्गभर्तुः त्वयि भजति विभूतिं पश्य शाखानुशाखाम् शिरसि विनिहितायां भक्तिनम्रे भवत्यां सपदि तनुभृतस्तामुन्नतिं प्राप्नुवन्ति मधुरिपुपदरक्षे यद्वशेनैव तेषाम् अनितरसुलभं तद्धामहस्तापचेयम् सकृतपि भुवनेऽस्मिन् शार्ङ्गिणः पादुके त्वाम् उपनिषदनुकल्पैरुत्तमाङ्गैर्दधानाः नरकमिव महान्तो नाकमुल्लङ्घयन्तः परिषदि निविशन्ते प्राक्तनानां गुरूणां शमदमगुणदान्तो दन्तवैदेशिकानां शरणमशरणानां मादृशां माधवस्य पदकमलमिदं ते पादुके रक्ष्यमासीत् अनुदयनिधनानाम् आगमानां निधानम् परिचितपदपद्मां पादुके रङ्गिणस्त्वां त्रिभुवनमहनीयां सादरं धारयन्तः निजशिरसि निलीनं देवि मन्दारमाल्यं निगमपरिमलैस्ते वासयन्तीव देवाः कनकसरिदनूपे कल्पवृक्षस्य भूष्णोः
पदकिसलयलग्ना पादुके मञ्जरी त्वं परिणतिमधुराणां याफलानां सवित्री वहसि निगमवृन्दैः सम्पदं षट्पदानां परिकलयसि चेन्मां पद्मवासा निषेव्ये पदकमलयुगे त्वं पादुके रङ्गभर्तुः अविदितनिगमानां नूनमस्मादृशानाम् अघटितघटनीते शक्तिराविष्कृता स्यात् श्रुतिशतशिरश्चूडापीडे निपीडयितुं क्षमे दुरितसरितामोघानेतानमोघविसर्पिणः क्रमपरिणमद्वेदश्रेणीशिखामणिघट्टना मसृणिततले रङ्गक्षोणीभृतो मणिपादुके जगज्जननरक्षणक्षपणसङ्गिनो रङ्गिणः पवित्रतममाद्रिये भगवतः पदत्रद्वयं शिवत्वकरणक्षमत्रिदिवसिन्धुसम्बन्धिनं प्रधाव्यचरणं निजं प्रणिदधाति यत्र प्रभुः यदद्वरभुजां शिरः पदयुगं च रङ्गेशितुः दृढं घटयितुं क्षमं भवति शेषशेषित्वतः शिरस्रमिदमस्तु मे दुरितसिन्धुमुष्टिन्धयं कदद्वविहति क्षमं किमपि तत्पदत्रद्वयम् समुत्क्षिपति चेतसि स्थिरनिवेशिता तावकी मुकुन्दमणिपादुके मुहुरुपासना वासना उदर्कपरिकर्कशानुपरिपर्वणाखर्वितान् अनर्थशतगर्भितान् अमरशम्बळी विभ्रमान् विगाहन्ते रङ्गक्षितिपदिपदत्रायिणि सकृत् वहन्तस्त्वामन्तर्विनिहितकुचेलव्यतिकराः मदोद्दामस्तम्बेरमकरटनिर्यन्मधुजरी मुकरामङ्गणभुवम् अधिदैवतमापतत्सु कल्पेषु अधिकारं भजतां पितामहानाम् अभिरक्षतु रङ्गभर्तुरेषा करुणा काचन पादुकामयीनः ध्रुवमिन्द्रियनागशृङ्खला वा निरयद्वारनिवारणार्गला वा अनपायपदाधिरोहिणी वा मम रङ्गेशविहारपादुके त्वं शरणागतसार्सवाहशीलां श्रुतिसीमन्तपदप्रसादनार्हाम् अधिरङ्गमुपास्महे मुरारेः महनीयां तपनीयपादुके त्वाम् इह ये भवतीं भजन्ति भक्त्या कृतिनः केशवपादुके नियुक्ताः कथयाम्ब तिरोहितं तृतीयं नयनं त्रीणि मुखानि वा किमेषां मधुवैरिपरिग्रहेषु नित्यं क्षमया त्वं मणिपादुके समेता तदपि क्षमसेन किं परेषां त्रिदशाधीश्वरशेखरे निवेशम् द्वितयं प्रतियन्ति रङ्गभर्तुः कतिचित् काञ्चनपादुके शरण्यम् अभयान्वितमग्रिमं करं वा भवती शेखरितं पदाम्बुजं वा भरताश्वसनेषु पादशब्दं वसुधाश्रोत्रसमुद्भवो मुनीन्द्रः पठति त्वयि पादुके ततस्त्वं नियतं रामपदादमिन्नभूमा मकुटेषु निविश्य दिक्पतीनां पदमेव प्रतिपद्य दैत्यहन्तुः परिरक्षसि पादुके पदं त्वं क्वनु भिद्येत गरीयसां प्रभावः
जगतामभिरक्षणे त्रयाणाम् अधिकारं मणिपादुके वहन्त्योः युवयोः परिकर्मकोटिलग्नं चरणद्वन्द्वमवैमिरङ्गभर्तुः पदरक्षिणि वत्सलानि कामं रघुवीरस्य पदाम्बुजादपि त्वं यदसौ भरतस्त्वयांशवत्वात् न पुनस्तादृशमन्वभूद्वियोगम् अभिगम्य मुकुन्दपादुके त्वाम् अपनीतातपवारणैः शिरोभिः हरितां पतयो दुरापमन्यैः अनगच्छायमवाप्नुवन्ति भोगम् अपहाय सितासितानुपायान् अरविन्देक्षणपादुके महान्तः त्वदनन्यतया भजन्ति वृत्तिं त्वदसाधारणभोगसाभिलाषाः प्रणमन्ति न वा विधेर्विपाकात् ययिमे रङ्गनरेन्द्रपादुके त्वाम् उपजातमनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गम् तव केशवपादुके प्रभावः मम दुष्कर्म च नन्वनन्तसारे नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवं प्रतीमः अस्त्रभूषणतयैव केवलं विश्वमेतदखिलं बिभर्ति यः अक्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते रामपादसह धर्मचारिणीं पादुके निखिलपातकच्छिदं त्वामशेषजगतामधीश्वरीं भावयामि वरताधिदेवताम् चूडाकपालव्यतिशङ्गदोषं विमोचयिष्यन्निव विष्णुपद्याः कृतादरः केशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वाम् त्वयैव नित्यं मणिपादरक्षे राजन्वती सृष्टिरियं प्रजानां स्त्रीराज्यदोषप्रशमाय नूनं निर्दिश्यसे नाथ विशेषणेन बिभर्षि नित्यं मणिपादुके त्वं विश्वम्भरं धाम निजेन भूम्ना तवानुभावश्चुलकीकृतोऽयं भक्तैरजस्रं भवतीं दधानैः परस्य पुंसः पदसन्निकर्षे तुल्याधिकारां मणिपादुके त्वाम् उत्तंसयन्ति स्वयमुत्तमाङ्गैः शेषासमं शेषगरुत्मदाद्याः मुकुन्दपादाम्बुजधारिणि त्वां मोहादनुत्तंसयतां जनानां मूर्ध्निस्थिता लिपयो भवन्ति प्रशस्तवर्णावळयस्तदीयाः भूमिश्रुतीनां भुवनस्य दात्री गुणैरनन्ता विपुला विभूत्या स्थिरा स्वयं पालयितुं क्षमानः सर्वं सहा शौरिपदावनि त्वं स्थैर्यं कुलक्षोणिभृतां विदत्से शेषादयस्त्वां शिरसा वहन्ति पदप्रसूता परमस्य पुंसः पृथ्वीमहिम्ना मणिपादुके त्वं दैत्याधिपानां बलिनां किरीटा निक्षेपणं ते यदि नाभ्यनन्दन् रङ्गेशपादावनिरङ्गधाम्नः सोपानतां प्राप्य वहन्त्यमीत्वा शेषो गरुत्मान्मणिपादपीठी त्वं चेति पादावनि विश्वमान्याः तुल्याधिकारा यदि किन्नु सन्तः त्वामेव नित्यं शिरसा वहन्ति परस्य पुंसः परमं पदं तत् बिभर्षि नित्यं मणिपादुके त्वम् अन्यादृशां व्योमसदां पदानि त्वय्यायतन्ते यदिदं न चित्रं
पादौ मुरारेः शरणं प्रजानां तयोस्तदेवासि पदावनि त्वं शरण्यतायास्त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेका अन्येषु पद्मा कमलासनाद्यैः अङ्गेषु रङ्गाधिपते श्रुतेषु पदावनि त्वामधिगम्य जातं पदं मुरारेरधिदैवतं नः क्षणं सरोजे क्षणपादुके यः कृतादरः किं कुरुते भवत्याः अकिञ्चनस्यापि भवन्ति शीघ्रं ब्रूकिङ्करास्तस्य पुरन्दराद्याः वहन्ति ये माधवपादुके त्वाम् उह्यन्त ये ते दिवि निर्विघाताः हंसेन नित्यं शरदप्रभासा कैलासगौरेण ककुद्मता वा रुद्रं श्रितो देवगणः स रुद्रः पद्मासनं सोऽपि च पद्मनाभम् सत्त्वामनन्तो न पुनस्त्वमन्यं कयेश पादावनि ते प्रभावः परस्य धाम्नः प्रतिपादनार्हां वदन्ति विद्यां मणिपादुके त्वाम् यतस्तवैवाधिगमे प्रजानां दूरीभवत्युत्तरपूर्वमंहः धन्या मुकुन्दस्य पदानुषङ्गात् धनीयता तेन समर्चिता त्वं वासस्तदीयो मणिपादरक्षे लक्ष्म्याळकामप्यद्धरीकरोति पदेन विष्णोः किमुतेतरेषां विसृज्य सङ्गं समुपासते त्वां करोषि तान् किं त्वमपेतकामान् कालेन पादावनि सत्यकामान् अभ्यासयोगेन निगृह्यमाणैः अन्तर्मुखैरात्मविदो मनोभिः मातस्त्वया गुप्तपदं प्रभावात् अन्वेषयन्त्यागमिकं निधानम् मूर्ध्ना दधानां मणिपादुके त्वाम् उत्तंसितं वा पुरुषं भवत्या वदन्ति केचित् वयमामनामः त्वमेव साक्षादधिदैवतं नः मूर्ध्ना सतामदस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीमवयन्ति पादुके भवतीं मूर्ध्ना सतामदस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीमवयन्ति पादुके भवतीम् श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे प्रभावपद्धतिः तृतीया मूर्ध्ना सतामदस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीमवयन्ति पादुके भवतीम् मूर्ध्ना सतामदस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीमवयन्ति पादुके भवतीम् श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे प्रभावपद्धतिः तृतीया।